ॐ अवतारिणे श्रीस्वामिनारायणाय नमः। ॐ अवतारिणे श्रीस्वामिनारायणाय नमः। ॐ अवतारिणे श्रीस्वामिनारायणाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाद्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्ठिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाध्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्ठिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाध्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्टिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाध्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्ठिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाध्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्टिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाध्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्टिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाध्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्ठिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाध्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्ठिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाध्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्ठिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाध्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्टिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवासुदेवाय नमः। ॐ नरनारायणाय नमः। ॐ प्रभवे नमः। ॐ भक्तिधर्मात्मजाय नमः। ॐ अजन्मने नमः। ॐ कृष्णाय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हरिकृष्णाय नमः। ॐ घनश्यामाय नमः। ॐ धार्मिकाय नमः। ॐ भक्तिनन्दनाय नमः। ॐ बृहद्व्रतधराय नमः। ॐ शुद्धाय नमः। ॐ राधाकृष्णेष्टदैवताय नमः। ॐ मरुत्सुतप्रियाय नमः। ॐ कालिभैरवाद्यतिभीषणाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जिताहाराय नमः। ॐ तीव्रवैराग्याय नमः। ॐ आस्तिकाय नमः। ॐ योगेश्वराय नमः। ॐ योगकलाप्रवृत्तये नमः। ॐ अतिधैर्यवते नमः। ॐ ज्ञानिने नमः। ॐ परमहंसाय नमः। ॐ तीर्थकृते नमः। ॐ तीर्थिकार्चिताय नमः। ॐ क्षमानिधये नमः। ॐ सदोन्निद्राय नमः। ॐ ध्याननिष्ठाय नमः। ॐ तपःप्रियाय नमः। ॐ सिद्धेश्वराय नमः। ॐ स्वतन्त्राय नमः। ॐ ब्रह्मविद्याप्रवर्तकाय नमः। ॐ पाषण्डोच्छेदनपटवे नमः। ॐ स्वस्वरूपाचलस्थितये नमः। ॐ प्रशान्तमूर्तये नमः। ॐ निर्दोषाय नमः। ॐ असुरगुर्वादिमोहनाय नमः। ॐ अतिकारुण्यनयनाय नमः। ॐ उद्धवाध्वप्रवर्तकाय नमः। ॐ महाव्रताय नमः। ॐ साधुशीलाय नमः। ॐ साधुविप्रप्रपूजकाय नमः। ॐ अहिंसयज्ञप्रस्तोत्रे नमः। ॐ साकारब्रह्मवर्णनाय नमः। ॐ स्वामिनारायणाय नमः। ॐ स्वामिने नमः। ॐ कालदोषनिवारकाय नमः। ॐ सच्छास्त्रव्यसनाय नमः। ॐ सद्यः समाधिस्थितिकारकाय नमः। ॐ कृष्णार्चास्थापनकराय नमः। ॐ कौलद्विषे नमः। ॐ कलितारकाय नमः। ॐ प्रकाशरूपाय नमः। ॐ निर्दम्भाय नमः। ॐ सर्वजीवहितावहाय नमः। ॐ भक्तिसम्पोषकाय नमः। ॐ वाग्मिने नमः। ॐ चतुर्वर्गफलप्रदाय नमः। ॐ निर्मत्सराय नमः। ॐ भक्तवर्मणे नमः। ॐ बुद्धिदात्रे नमः। ॐ अतिपावनाय नमः। ॐ अबुद्धिहृते नमः। ॐ ब्रह्मधामदर्शकाय नमः। ॐ अपराजिताय नमः। ॐ आसमुद्रान्तसत्कीर्तये नमः। ॐ श्रितसंसृतिमोचनाय नमः। ॐ उदाराय नमः। ॐ सहजानन्दाय नमः। ॐ साध्वीधर्मप्रवर्तकाय नमः। ॐ कन्दर्पदर्पदलनाय नमः। ॐ वैष्णवक्रतुकारकाय नमः। ॐ पञ्चायतनसन्मानाय नमः। ॐ नैष्टिकव्रतपोषकाय नमः। ॐ प्रगल्भाय नमः। ॐ निःस्पृहाय नमः। ॐ सत्यप्रतिज्ञाय नमः। ॐ भक्तवत्सलाय नमः। ॐ अरोषणाय नमः। ॐ ॐ दीर्घदर्शिने नमः। ॐ षडुर्मिविजयक्षमाय नमः। ॐ निरहङ्कृतये नमः। ॐ अद्रोहाय नमः। ॐ ऋजवे नमः। ॐ सर्वोपकारकाय नमः। ॐ नियामकाय नमः। ॐ उपशमस्थितये नमः। ॐ विनयवते नमः। ॐ गुरवे नमः। ॐ अजातवैरिणे नमः। ॐ निर्लोभाय नमः। ॐ महापुरुषाय नमः। ॐ आत्मदाय नमः। ॐ अखण्डितार्षमर्यादाय नमः। ॐ व्याससिद्धान्तबोधकाय नमः। ॐ मनोनिग्रहयुक्तिज्ञाय नमः। ॐ यमदूतविमोचकाय नमः। ॐ पूर्णकामाय नमः। ॐ सत्यवादिने नमः। ॐ गुणग्राहिणे नमः। ॐ गतस्मयाय नमः। ॐ सदाचारप्रियतराय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः। ॐ अवतारिणे श्रीस्वामिनारायणाय नमः। ॐ अवतारिणे श्रीस्वामिनारायणाय नमः। ॐ अवतारिणे श्रीस्वामिनारायणाय नमः। सहजानंद स्वामी महाराजनी जय। हरि कृष्ण महाराजनी जय। स्वामी नारायण भगवाननी जय।